सुनते हैं श्री लक्ष्मी नृसिंह ऋणमोचन स्तोत्र। देव कार्य सिद्ध्यर्थं संभव समुद्भवम् श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितं वामागं भक्तान्मावरदायकम् श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रालादरं शङ्खं गदाचक्रायुधधरं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं वरदं मनोवाचितं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेनाहतं दारिद्र्यं बन्धमोचनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं धनकोशः परिपूर्त्यये श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। कुरग्रहपीडानाशं कुरुते मङ्गलं शुभं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। वेदाङ्गयत्नेशं रुद्रब्रह्मादिवन्दितं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। व्याधिदुःखं परिहारं समूलशत्रुनिखण्डनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। विद्याविजयदायकं पुत्रपौत्रादिवर्धनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। भुक्तिं मुक्तिं प्रदायकं सर्वसिद्धिकरं नृणां श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। उग्रवीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। यः पठेत् इदं नित्यं सङ्कटमुक्तये अरुणिविजयी नित्यं धनं शीघ्रमाप्नुयात्। देवकार्यसिद्ध्यर्थं सम्भव समुद्भवम् श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितं वामागं भक्तान्मावरदायकम् श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रालादरं शङ्खं गदाचक्रायुधधरं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं वरदं मनोवाचितं
श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेनाहतं दारिद्र्यं बन्धमोचनम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं धनः कोशः परिपूर्त्यये श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। कुलग्रहपीडानाशं कुरुते मङ्गलं शुभम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदाङ्गयज्ञेशं रुद्रब्रह्मादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। व्याधिदुःखं परिहारं समूलशत्रुनिखण्डनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। विद्याविजयदायकं पुत्रपौत्रादिवर्धनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। भुक्तिं मुक्तिं प्रदायकं सर्वसिद्धिकरं नृणां श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। उग्रवीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। यः पठेत् इदं नित्यं सङ्कटमुक्तये अरुणि विजयी नित्यं धनं शीघ्रं माप्नुयात्। देवकार्यसिद्ध्यर्थं सम्भवं समुद्भवम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितं वामागं भक्तान्मावरदायकम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रालादरं शङ्खं गदाचक्रयुधरं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं वरदं मनोवाचितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेनाहतं दारिद्र्यं बन्धमोचनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं धनः कोशः परिपूर्त्यये श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। कुलग्रहपीडानाशं कुरुते मङ्गलं शुभम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदाङ्गयज्ञेशं
रुद्रब्रह्मादिवन्दितम् श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये व्याधिदुःखं परिहारम् समूलशत्रुनिखण्डनम् श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये विद्याविजयदायकम् पुत्रपौत्रादिवर्धनम् श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये भुक्तिं मुक्तिं प्रदायकम् सर्वसिद्धिकरं नृणाम् श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये उग्रवीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रम् मृत्युं नमाम्यहम् यः पठेत् इदं नित्यं सङ्कटमुक्तये अरुणी विजयी नित्यं धनं शीघ्रं माप्नुयात् देवकार्यसिद्ध्यर्थं सम्भं समुद्भवम् श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितं वामागम् भक्तान्मावरदायकम् श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये अन्त्रालादरं शङ्खं गदाचक्रायुधधरम् श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं वरदं मनोवाचितम् श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये सिंहनादेनाहतं दारिद्र्यं बन्धमोचनम् श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं धनकोशः परिपूर्त्यये श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये कुरग्रहपीडानाशं कुरुते मङ्गलं शुभम् श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये वेदाङ्गयत्नेशं रुद्रब्रह्मादिवन्दितं श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये व्याधिदुःखं परिहारम् समूलशत्रुनिखण्डनम् श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये विद्याविजयदायकम् पुत्रपौत्रादिवर्धनम् श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये भुक्तिं मुक्तिं प्रदायकम् सर्वसिद्धिकरं नृणाम् श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये
उग्रवीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् यः पठेदिदं नित्यं सङ्कटमुक्तये अरुणी विजयी नित्यं धनं शीघ्रं माप्नुयात् देवकार्यसिद्ध्यर्थं स्तम्भं समुद्भवम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितं वामागं भक्तान्मावरदायकम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रालादरं शङ्खं गदाचक्रयुधरं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं वरदं मनोवाचितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेनाहतं दारिद्र्यं बन्धमोचनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं धनकोशः परिपूर्त्यये श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये कुरग्रहपीडानाशं कुरुते मङ्गलं शुभम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदाङ्गयज्ञेशं रुद्रब्रह्मादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये व्याधिदुःखं परिहारं समूलशत्रुनिखण्डनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये विद्याविजयदायकं पुत्रपौत्रादिवर्धनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये भुक्तिं मुक्तिं प्रदायकं सर्वसिद्धिकरं नृणाम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये उग्रवीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् यः पठेदिदं नित्यं सङ्कटमुक्तये अरुणी विजयी नित्यं धनं शीघ्रं माप्नुयात्